श्रीमच्छंकर भगवत्पादरचितं हनुमत्पञ्चरत्नम्। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमद्य भावये हृद्यं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगम् अम्बुजदलविपुललोचनोदारम् कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपःपाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति। इति श्रीमत्परमहंसपरिव्राजकाचार्याणां श्रीगोविन्दभगवत्पूज्यपादशिष्याणां श्रीमच्छङ्करभगवतां कृतौ हनुमत्पञ्चरत्नं सम्पूर्णम्। श्रीमच्छङ्करभगवत्पादरचितं हनुमत्पञ्चरत्नम्। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमद्य भावये हृद्यं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं शम्बरवैरिशरातिगम् अम्बुजदलविपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपःपाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति। इति श्रीमत्परमहंसपरिव्राजकाचार्याणां श्रीगोविन्दभगवत्पूज्यपादशिष्याणां श्रीमच्छङ्करभगवतां कृतौ हनुमत्पञ्चरत्नं सम्पूर्णम्। श्रीमच्छङ्करभगवत्पादरचितं हनुमत्पञ्चरत्नम्। वीताखिलविषयेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमद्य भावये हृद्यं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं शम्बरवैरिशरातिगम् अम्बुजदलविपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपःपाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति। इति श्रीमत्परमहंसपरिव्राजकाचार्याणां श्रीगोविन्दभगवत्पूज्यपादशिष्याणां श्रीमच्छङ्करभगवतां कृतौ हनुमत्पञ्चरत्नं सम्पूर्णम्।